पूर्वं सर्वसौभाग्यवर्धनम् ओंकारपरमात्तच्च नरनारायणात्मकः मोक्षलक्ष्मी प्राणकान्तो वेङ्कटाचलनायकः करुणापूर्णहृदयाडेङ्गारितपदौद्गतः शास्त्रप्रमाणगम्यस्य यमाध्यष्टाङ्गगोचरः भक्तलोकैकवरतो वरेण्यो भयनाशनः यजमानस्वरूपस्य हस्तन्यस्य सुदर्शनः रमावतारमङ्गेशो नागारजमधुप्रियः यज्ञेशो गतिदातां जगति वल्लभो वरः रक्षस्सन्दोकसंवर्ता वर्तद्वीरगपुङ्गवः ध्यानधर्मपरो यानि गणश्यामलविग्रहः अरादि सर्वदेवेभ्यो रामो यदुकुलाग्रणीः श्रीनिवासो महातेजो देहत्वे तत्त्वसन्निधिः स्वमर्त्यरक्षरूपत्यरूपवान् भावनो यतः सर्वेभ्यः गमनाकान्तो लक्ष्मीकल्लावसम्मुखः चतुर्मुखप्रतिष्ठाकाराजराजवरप्रदः चतुर्वेदशिरोरत्नं रमणो नित्यवैभवः यादवर्गपरित्राता नारदादिमुनिस्तुतः यादवासरवासी च यद्यद्भक्तार्तिभञ्जनः लक्ष्मीप्रसादको विष्णुं देवेशो रम्यविग्रहः माधवो लोकनाथस्य लालिताखिलसेवकः यक्षगन्धर्ववर्तः कुमारो मातृकार्चितः रडत्बालकपोडीर सेडशैलघृतत्सलः षाड्गुण्यपरिपूर्णस्य द्वैतदोषनिवारणः तिर्यग्जन्निबद्धाङ्ग्रस्तनेत्रानन्दकरोत्सवः द्वादशोत्तमनीलस्य दरिद्रजनरक्षकः शत्रुकृत्यादिभिर्लिप्तो भुजङ्गशयनप्रियः जाग्रज्जगत्यवादत्ते दिष्टपरिपालकः वरेण्यः पूर्णबोधस्य जन्मसंसारभेटजं कार्तिकेयवबुद्धानि यदिशेखरभावितः नरकादिभयध्वंदिरदोत्सवकलाधरः लोकाप्तामुख्यमूर्तिश्च केशवाभ्यवतारवान् शास्त्रश्रुतानन्दलीलो यमशिक्षानिबर्गणः मानसंरक्षणपरः इरिणाङ्गुरधान्यतः नेत्रहीनाक्षितानि च मतिहीनमतिप्रदः हिरण्यदानग्राही च मोकजान्नकृन्दनः दधिरासाक्षधार्यत्येण्यातुदानविनाशनः यजुर्वेदशिखागम्यो वेङ्कटो दक्षिणास्थितः सारपुष्करणीतीरो रात्रौ देवगणार्चितः यत्तवद्भरसन्दाता तीर्यबाद्धनविर्धकृते क्लेङ्कारजापिकाम्यार्थप्रदानसदयांतरः सर्वसिद्ध्यन्दाता नमस्तद्दुरवेक्षितः मोहिदाखिललोकस्य नानारूपव्यवस्थितः राजीवलोचनो यज्ञो वरागो गणवेङ्कटः तेजोराशीक्षणस्वामि हार्ता विद्यानिवारणः इति श्रीवेङ्कटेशनाम्नामट्टोत्तरं शतं प्रातःप्रातसमुत्थाय यत्पठेद्भक्तिमान्नरः सर्वेष्ठार्थानवाप्नोति श्रीवेङ्कटेशप्रसादतः इति श्रीसनत्कुमारसंहितायां श्रीवेङ्कटेशस्य दिव्यष्टोत्तरशतनामसम्पूर्णं